व्यवसायो व्यवस्थान संस्थान स्थानगो ध्रुवः परद्धि परमस्वस्थ सुष्ठ पुष्ट सुखेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमश्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणतः प्रणवः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरघोषितः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः रुद्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावलस्तानो प्रमाणं दीर्घमव्ययम् वैतो नतो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्वविष्टो भूतल्मयूतो महामकः नक्षत्रनेमि नक्षत्री सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतः सुमुखः सूक्ष्म सुघोष सुखदः सुहृतो मनोहरोचितक्रोधो वीरबाहु विदारणः स्वापनः सर्वसुव्यापी नैकात्मा नैककर्मकृतो वत्सरो वत्सलो वत्सी रत्नगर्भोदयेषु शरीरभूतभूतोक्ता कपिलो भूरिदक्षिणः सोमको सोमा पुरुषोत्तमः विनयोदयसत्यक्रमः अहो निधिरनन्तात्मा महोदतिशयोत्तमः अजो महाशस्वभाव्यो चितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मादिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदार्थिदशादर्शो महाशुण्डकृतार्थकृतो महावराहो गोविन्द सुषेण कनकाङ्कदिः पूज्यो कबीरो भवनो मुक्तश्चक्रगदाधरः वेदस्वाङ्गोजितकृष्णो दृढसङ्कर्षणो च्युतः वर्णो वारुणो वृक्षः पुष्कराक्षो महामनः गोहितो गोपति गोप्ता वृषभाक्षो वृषप्रियः अनिवर्त्य निवृत्तात्मा संक्षेप्ता क्षेमपुष्टिवः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छ स्वर्गसदानन्दो नन्दी ज्योतिर्गणेश्वरः कामदेवः कामकालः कामी कान्तकृतागमः अनिर्देशः विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मतो ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाब्रह्मो महाकर्मा महातेज महोरगः महाकृतो महायज्ञ महायज्ञो महाबली सव्यस्तवप्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूर्णैता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहरिः सद्गति सत्पति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामनः पूर्वावासो वासुदेव सर्वासुनिलयो नलः दत्पः दत्पतो दृप्तो दुर्गलोकपराजितः विश्वमूर्ति महामूर्ति तीर्थमूर्ति अमूर्तिमान्
अनेकमूर्तिरव्यक्ता शतमूर्ति शताननः एकोनैकः लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो पराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यमृता श्रीरक्षाकरः अमानी मानदो मान्यो लोकस्वामी विलोकगुरुः सुमेधा मेधयो धन्या सत्यमेधा धराधरः तेजो विशो चक्रमो विक्रमो यक्षो नैकशृङ्गो गदाग्रजः चतुर्बाहु चतुर्व्यूहा चतुर्दशी चतुरात्मा चतुर्भावा चतुर्वेदविजेतः समावर्तो विवृतात्मा दुर्जयो दुर्नितमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिणः शुभाङ्गो लोकसुलोचनः अर्को वायुजनशृङ्गीरयन्तः सर्वविद्यैः सुवर्णबिन्दुरक्षोधा पर्जन्यः पावनो निलः अमृताशो नभवतु सर्वज्ञो सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित्सत्प्रतापनः नैक्रोधो हिंवरो शान्तः चाणूराग्निशूदनः सहस्राक्षी सप्ततीर्था सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्तो भयकृद्भयनाशनः अनुबृहत्कृशस्थूलो सोऽंशवर्धनः बालकृत्कथितो योगी योगीशः सर्वकामदः आश्रमाश्रमणः श्यामः सुवर्णो वायुवाहनः गङ्गायनः पवित्राय प्रियबोधः प्रियकृत्प्रीतिवर्धनः विवाह सखी योगी रविविलोचनः सूर्य सविता रविलोचनः अनन्तो भूतभूर्भोक्ता सुखदो नैकलोकजः अनिर्विण्णः सदा नश्ची लोकाधिष्ठानमद्भुतः सनातनकपिलव्ययः स्वस्तिदः स्वस्तितो स्वस्ति स्वस्तिभुः स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रमोचितशासनः शब्दाधिका शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणाक्षण्यापरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुःस्वप्नः